तेषुपरणं मया चितं ब्राह्मणाय दद्यात् ब्रह्महत्या वा एते ग्रन्थे ये ब्राह्मणा तेषुपरणं पठन्ते ते सोमं प्राप्नुवन्ते आसहस्रापन्ते पुनन्ते ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देवसवितः प्रजावत्सो बीसो भगं परातो सप्नयज्ञो शुभा विश्वानि देव सवितरदुरितानि पराशुभा यद्भद्रन्तनमहाशुभा मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वेन सन्तोषधीः मधुनक्तमुतोषसि मधुमपार्थिवो रजः मधुद्योरस्तु न पिता मधुमान्नो वनस्पतिर्मधुमाग्नो अस्तु सूर्यः माध्वीगावो भवन्तु नः य इमाद्यसुपरणं मया चितं ब्राह्मणाय दद्यात् भ्रूणहत्या वा एते ग्रन्थे ये ब्राह्मणा तेषुपरणं पठन्ते ते सोमं प्राप्नुवन्ति आसहस्रापन्ते पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मदेवानां पदवी कवीनामुषसा विप्राणां महिषो मृगाणां स्वेनो पुत्राणां सदेतिर्वना नागोंशो भवेत्तमत्यतिरे खग्गोंशसो जिषदसो दन्तरिष्ये सद्धोता वेदि सदतेर्दृणो न सत वृषद्वारसद्वातसद्भ्यो मसत्सब्जा गोचारोत च अद्रिजागृतं बृहत् रुचे त्वा समिस्तो वन्ते सरितो नुधेना